श्रियकान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीशेषशायिने अनन्तपद्मनाभाय मङ्गलम् स्यानन्दूरपुरी भाग्यभव्यरूपाय विष्णवे आनन्दसिन्धवे अनन्तपद्मनाभाय मङ्गलम् हेमकूटविमानान्तः भ्राजमानाय हारिणे हरिलक्ष्मी समेताय पद्मनाभाय मङ्गलम् हरिलक्ष्मी समेताय पद्मनाभाय मङ्गलम् श्रीवैकुण्ठविरक्ताय शङ्खतीर्थाम्बुधेः तटे श्रीवैकुण्ठविरक्ताय शङ्खतीर्थाम्बुधेः तटे रमया रममाणाय पद्मनाभाय मङ्गलम् रमया रममाणाय पद्मनाभाय मङ्गलम् अशेषचिदचिद्वस्तु शेषिणे शेषशायिने अशेषचिदचिद्वस्तु शेषिणे शेषशायिने अशेषदायिने अनन्तपद्मनाभाय मङ्गलम् अशेषदायिने अनन्तपद्मनाभाय मङ्गलम् यत्पदं परमं सेव्यं सदा पश्यन्ति सूरयः सेनापतिमुखास्तस्मै पद्मनाभाय मङ्गलम् चतुर्मुखेश्वरमुखैः पुत्रौत्रादिशालिने चतुर्मुखेश्वरमुखैः पुत्रौत्रादिशालिने समस्तपरिवाराय पद्मनाभाय मङ्गलम् समस्तपरिवाराय पद्मनाभाय मङ्गलम् दिवाकरयतीशानयोगी हृत्पद्मभानवे दिवाकरयतीशानयोगी हृत्पद्मभानवे परस्मै ब्रह्मणे अनन्तपद्मनाभाय मङ्गलम् परस्मै ब्रह्मणे अनन्तपद्मनाभाय मङ्गलम् पराङ्कुशप्रबन्धोक्तिप्रथिताय परमात्मने पराङ्कुशप्रबन्धोक्तिप्रथिताय परमात्मने पूर्णाय महते अनन्तपद्मनाभाय मङ्गलम् पूर्णाय महते अनन्तपद्मनाभाय मङ्गलम् वञ्चिभूपशिरोरत्नरश्मिनीराजिताङ्ग्रये वञ्चिभूपशिरोरत्नरश्मिनीराजिताङ्ग्रये वाञ्छिताखिलदायास्तु पद्मनाभाय मङ्गलम् वाञ्छिताखिलदायास्तु पद्मनाभाय मङ्गलम् सर्वावयवसौन्दर्यसौवर्णसुषमाजुषे सर्वावयवसौन्दर्यसौवर्णसुषमाजुषे सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम् सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम् योगेश्वराय कृष्णाय नरसिंहाय योगिने योगेश्वराय कृष्णाय नरसिंहाय योगिने योगमुद्राभिरामाय पद्मनाभाय मङ्गलम् आनमुद्राभिरामाय पद्मनाभाय मङ्गलम् अनन्तपुरनाथाय निरन्तरदयामुचे अनन्तपद्मनाभाय नित्यश्रीः नित्यमङ्गलम् इति श्री अनन्तपद्मनाभमङ्गलस्तोत्रम्।